ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीजमन्त्र ॐ ऐं क्लीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमलम् श्री गुरुक्षेत्रम् ॐ ऐं गुरुवे नमः। श्री गुरुक्षेत्र बीजमन्त्र शमनम् श्री गुरुक्षेत्रम् ॐ चामुण्डायै विद्महे सर्वसमर्थम् सर्वार्थसमर्थम् श्री गुरुक्षेत्रम् ॐ मानव मनस्सामर्थ्यदाता श्री अनिरुद्धाय नमः। ॐ कर्मकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी प्रचोदयात्। ॐ कर्मकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी प्रचोदकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी प्रचोदयात्। सम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी कर्मकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी प्रचोदयात्। अरिष्टसम्मनकारिण्ये च धीमहि वा गौरी प्रचोदयात्। ॐ ब्रह्मकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी प्रचोदयात्। ॐ ब्रह्मकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी प्रचोदयात्। ॐ त्र्यम्बकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि ॐ त्र्यम्बकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि तन्नो शिवगङ्गा गौरी प्रचोदयात्। ॐ त्र्यम्बकाये च विद्महे अरिष्टसम्मनकारिण्ये च धीमहि।